గణేశాయ నమః గణేశాయ నమః అనుకుంటూ ఆ గణపతిని స్మరించుకుంటూ ప్రతి కార్యక్రమం ఇదని కాదు, మన జీవితంలో తలపెట్టే ఏ కార్యక్రమాలైనా సరే నిర్విఘ్నంగా జరిపించు స్వామి అని మనసులో కోరుకుని ఆ పట్లం మీద ఏదైతే ఉందో కంకణాలకి ఆ ధాన్యానికి కూడా ఆ యొక్క గరికలు కూర్చేయవలసిందిగా. జై శ్రీరామ్, జై శ్రీరామ్. श्री गुरुभ्यो नमः। हरि ओम नमः। विघ्ननायकाय नमः, सुमुखाय नमः, दुर्मुखाय नमः, बुद्धाय नमः, विघ्नराजाय नमः, गजाननाय नमः, भीमाय नमः, प्रमोदाय नमः, नामोदाय नमः, सुरानन्दाय नमः, मदोत्कटाय नमः, हेरम्बाय नमः, शम्बराय नमः, शम्भवे नमः, लम्बकर्णाय नमः, महाबलाय नमः, नन्दनाय नमः, गणपतये नमः, बुद्धिप्रियाय नमः, क्षिप्रप्रसादनाय नमः, रुद्रप्रियाय नमः, गणाध्यक्षाय नमः, उमापुत्राय नमः, अघुनाशकाय नमः, कुमारगुरवे नमः, ईशानपुत्राय नमः, मूषकवाहनाय तुम्बुरवे नमः, सिंहवाहनाय नमः, मोहिनी प्रियाय नमः, कटंकटाय नमः, राजपुत्राय नमः, शालकाय नमः, संहिताय नमः, अमिताय नमः, कोशुजयाय नमः, दिगाय नमः, भूपतये नमः, भुवनपतये नमः, भूतानांपतये नमः, अव्ययाय नमः, विश्वकर्त्रे नमः, विश्वमुखाय नमः, विश्वरूपाय नमः, निधये नमः, दृढये नमः, कवये नमः, कवीनां वृषभाय नमः, ब्रह्मण्याय नमः, ब्रह्मणस्पतये नमः, ज्येष्ठराजाय नमः, निधिपतये नमः, निधिप्रियपतिप्रियाय नमः, हिरण्मयपुरान्तस्थाय नमः, सूर्यमण्डलपथिकाय नमः, करहति विद्या विद्वस्ताय नमः, पादाहति चितक्षतये नमः, सद्योजातस्वर्णमुञ्ज मेखलने नमः, दुर्निमित्तहृदये नमः, दुष्पट्नहृदये नमः, प्रसारहाराय नमः, गुणिने नमः, नादप्रतिष्ठिताय नमः, स्वरूपाय नमः, सर्वनेत्राय वासाय नमः, वीरासनाश्रयाय नमः, वेदाम्बराय नमः, खण्डा तदाय नमः, खण्डेन्दुकृतशेखराय नमः, चन्द्राङ्गश्यामदनादशनाय नमः, बालेन्द्राय नमः, चतुर्भुजाय नमः, योगाधिपाय नमः, तारकस्थाय नमः, वृषाय नमः, गजकन्दकाय गणाधिराजाय नमः, विधिकस्थिराय नमः, गजपतिध्वजने नमः, देवदेवाय नमः, स्मरप्राणदेवकाय नमः, वायुकेलकाय नमः, विपश्चित्तवरहराय नमः, नादोन्नादपिण्डबलाहकाय नमः, वराहर धनाय नमः, वृत्तिन्द्रियाय नमः, व्याघ्राचराम्बराय नमः, इच्छासिद्धिधराय नमः, देवत्रात्रे नमः, दैत्यविवर्तनाय नमः, शम्भुभक्त्रोद्भवाय नमः, शम्भुकोपघ्ने नमः, शम्भास्यभुवे नमः, शम्भुतेजसे नमः, शोकाहारिणे नमः, गिरीशुकावहाय नमः, उमाङ्गमलजाय नमः, गौरीतेजभुवे नमः, स्वर्तुनिभवाय नमः, यज्ञकामाय नमः, महानादाय नमः, शुभननाय नमः, सर्वदेवात्मने नमः, कपुप्रत्यग्ने नमः, व्योमफलाय नमः, नमः, पुत्रशिरोधराय नमः, सर्पाङ्गुलीकाय नमः, भूमध्यसंस्थितकराय नमः, विद्यामदोत्कटाय नमः, योमनाभये नमः, श्रीहृदयाय नमः, निर्पृष्ठाय नमः, चिस्तयक्षगन्धर्वरक्षकिन्नरमानुषाय नमः, पृथ्वीकटे नमः, लिंगाय नमः, दस्त्रजारुकाय नमः, मुनिपते नमः, पुष्टाय नमः, तनवे नमः, लाङ्गूलाय नमः, हृदयालाननिश्चलाय नमः, पद्मकर्षाकृता विलेकरधरोरुकाय नमः, भक्तध्याननिकटाय नमः, पूजावारिनिवारिताय नमः, प्रतापिने नमः, कश्यपसुताय नमः, हनपाय नमः, नमः, बलिने नमः, धार्मिकाय नमः, प्रथमाय नमः, मध्यस्थाय नमः, देवराशिरो धृतपदाय नमः, नन्दानन्दितपेटश्रिये नमः, महामदायिनी पेठाय नमः, तेजोपति शिरोरत्नाय नमः, कमये नमः, स्थूलकुक्षये नमः, पेनवक्षसे नमः, बृहद्बोधये नमः, पेनस्कन्धाय नमः, कम्बकण्ठाय नमः, मक्कनवामरदाय नमः, तुंगाय सत्यदन्ताय नमः, महाहरवे नमः, हरस्वनेत्रत्रयाय नमः, शूर्पकर्णाय नमः, विपीडमस्तकाय नमः, सर्वयज्ञोपवीतकाय नमः, सर्वकक्ष्योदराबन्धाय नमः, राजोत्तरीकाय नमः, रक्ताम्बराय नमः, वेदाम्बराय नमः, श्वेतमाल्य विभूषणाय नमः, श्वेतचामरवीजिताय नमः,
सर्वमङ्गलमाङ्गल्याय नमः सर्वदैकनाशने नमः शादी मञ्जरीभृते नमः वल्लीधराय नमः वशिने नमः అందరూ కూడా ఒక్కొక్క గరిక కోసం చేస్తూ ఉండండి అమ్మా. ఎవరి దగ్గరైనా అయిపోతే చెయ్యి పైకెత్తితే వస్తారండి. ఒక్కొక్క గరిక పూజ మాత్రమే చేస్తూ ఉండండి అందరూ కూడా. సంపల్లవోపఘ్నసేవాయ నమః ఉన్మిత్రమదప్రవాయ నమః విక్రకుండఘ్నజననాయ నమః ద్రావిణీ సిద్ధిసత్కృతాయ నమః తీవ్ర ప్రసన్ననయనాయ నమః ज्वालिनी पादितैकदश्रये नमः ओभरी मोहनाय नमः भोगदायिनी कान्तिपण्डिताय नमः कामैकान्त भक्तश्रिये नमः अधिष्ठितवसुन्धराय नमः वसुन्धराय नमः सौण्डी सौन्दर्यपण्डिताय नमः अनन्तानन्दसुखदाय नमः सुमङ्गलसुमङ्गलाय नमः इच्छासिद्धिज्ञानसिद्धि क्रियासिद्धिनैषेन्द्राय नमः श्रीनिकेतनाय नमः गुरुगुप्तप्रदाय नमः పూజ చేస్తున్నాను. రెండే సీట్ల నక్షత్రం చేస్తూ ఉండండి. గణేశాయ నమః అనుకుంటూ చేస్తూ నక్షత్రం చేయండి అందరూ కూడా. अप्रमेयाय नमः गजरामरामाय नमः ओम अनाविलाय नमः अप्रजदाय नमः अच्युताय भागेशाय नमः आधाराय नमः आधाराय वज्राय नमः आकुवेदाय नमः आशावराय नमः आकुमहाय नमः इंदीवरा सरस्यामाय नमः इंद्रनन्दनाय नमः सप्रियाय नमः दाभागाय नमः याधाम्य नमः दयाप्रिय नमः विश्वासु विघ्नाय गुरुदेव नमाय नमः ईयात्रविघ्नाय नमः वेदाय नमः गुरुब्रह्मोदय नमः रकाय नमः ओहमोहाधुरासदाय नमः अर्घ्यशामोदय नमः प्रत्यशुद्धिप्रवर्तकाय नमः अर्घ्यसिद्धैकघोराय नमः अतत्तानयोगाय नमः स्वात्मानान्तालोकरक्षाय नमः सुरद्धिर्गोदाय नमः वीराजदर्शकाय नमः ईश्वराय नमः ईश्वर्याय नमः ऐकावस्यप्रदाय नमः ऐरं समोन्मेषाय नमः ऐराय नमः सर्वदिशामन्धाय नमः सतये नमः विश्वस्मै स्थावराय जगवाय नमः यस्मै नमः ओम ज्ञानविस्तराय नमः ओम आयुर्वेदाय नमः ओम धनुर्वेदीयाय नमः ओम गांधर्वाय नमः ओम काव्यनाटकाय नमः ओम वैखासाय नमः ओम व्यक्ताय नमः ओम सचेतनाय नमः ओम अचेतनाय नमः ओम बन्धाय नमः ओम मोक्षाय नमः ओम सुखाय नमः ओम भोगाय नमः ओम अयोगाय नमः ओम सत्याय नमः ओम हरवे नमः ओम महते नमः ओम तुष्टये नमः ओम पुण्य एकाक्षराधाराय नमः ओम एकाक्षरपरायणाय नमः ओम एकाक्षधिये नमः ओम एकवीराय नमः ओम एकानेकस्वरूपधृते नमः ओम द्विरूपाय नमः ओम द्विभुजाय नमः ओम द्व्यक्षाय नमः ओम द्विरदाय नमः ओम द्वीपरक्षकाय नमः
ब्रह्मा शिवा मे अस्तु सदा शिवो అందరూ కూడా కళ్ళగట్టుకుని ఎవరెవరైతే పూజ చేశారో ఆ ప్రదేశంలో ఉన్న సూత్రాల మీద వేసేసుకోండి. అందరూ కూడా ఆవాహిత సూత్రాధిష్టాన దేవతాభ్యో నమః వేదోక్తమంత్ర పుష్పసహిత ఆత్మ ప్రదక్షిణ నమస్కారాన్ని సమర్పయామి. గడికి కింద ఉన్నటువంటి సూత్రాన్ని తీసి ఆడవారైతే పక్కవారిని చేతితో ఎడం చేతి కట్టించుకోండి. వారికి బ్రాహ్మణులు వచ్చి కడతారు. ఏమండి సాయి గారు